हरि ओम् नमस्कारः। संस्कृतभाषायाः आरम्भः कुतः करणीयः इति बहूनां सन्देहः। रामायणसदृशग्रन्थाः वृद्धाप्ये पठनीयाः इत्यादिकं वदन्ति, किन्तु इदानीन्तनाः वयं तथा न चिन्तयामः। संस्कृतभाषा समृद्धा भाषा, संस्कृतभाषा विश्वभाषा भवितुमर्हति। संस्कृतभाषा वैज्ञानिकी भाषा, अतः संस्कृतस्य किञ्चित् ज्ञानं बालानां कृते बाल्ये वयसि एव भवतु इति चिन्तनं कुर्मः। अतः बाल्यतः एव संस्कृतं पठितुम् एका व्यवस्था संस्कृतभारतीसंस्थायाम् अस्ति। अतः बालकाः पञ्चमीकक्षातः वर्षचतुष्टयं क्रमशः सोपानपद्धत्या किञ्चित् संस्कृतं पठितुम् अर्हन्ति। तदर्थं तैः नित्यं यत् पठन्तः सन्ति तस्य परित्यागः कर्तव्यः अपि नास्ति। ते यत् पठन्तः सन्ति तेन सहैव विद्यालये एव एतदपि पठितुं शक्नुवन्ति। एताः परीक्षाः सरलपरीक्षाः इति उच्यन्ते। सरला, सरसा, सुखदा इत्यादि पुस्तकानि तत्र भवन्ति। अत्र पश्यन्तु, अत्र सोपानचतुष्टयम् अस्ति। पञ्चमीकक्षायां प्रथमं पुस्तकं पठन्ति, अनन्तरं षष्ठकक्षायां द्वितीयं, सप्तम्याम्, अष्टम्याम् एवं छात्राः पठितुं शक्नुवन्ति। सप्ताहे एकघण्टां पठन्ति चेत् पर्याप्तं। सुलभतया अवगन्तुमपि शक्नुवन्ति। तावदेव न, वर्षान्ते परीक्षां लिखित्वा प्रमाणपत्रमपि प्राप्तुं शक्नुवन्ति। तदर्थं संस्कृतभारती वेब्सैट् सम्पर्कं कुर्वन्तु। अस्मिन् विषये भवन्तः इतोपि ज्ञातुं शक्नुवन्ति। पुनर्मिलामः। भरतभुवि परिलसित काव्य मनोज्ञ भाषा।